श्रीगुरुभ्यो नमः। हरिः ॐ नवग्रहसूक्तम्। ॐ आसत्येन रजसा वर्तमानः। आसत्येन रजसा वर्तमानः। आसत्येन रजसा वर्तमानः। निवेशयन्नमृतं मर्त्यं च। निवेशयन्नमृतं मर्त्यं च। निवेशयन्नमृतं मर्त्यं च। आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च। आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च। आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च। हिरण्ययेन सविता रथेन। हिरण्ययेन सविता रथेन। हिरण्ययेन सविता रथेन। आदेवो याति भुवना विपश्यन्। आदेवो याति भुवना विपश्यन्। आदेवो याति भुवना विपश्यन्। हिरण्ययेन सविता रथेन देवो याति भुवना विपश्यन्। हिरण्ययेन सविता रथेन देवो याति भुवना विपश्यन्। हिरण्ययेन सविता रथेन देवो याति भुवना विपश्यन्। अग्निन्धूतं वृणीमहे। अग्निन्दूतं वृणीमहे। अग्निन्दूतं वृणीमहे। होतारं विश्ववेदसम्। होतारं विश्ववेदसम्। होतारं विश्ववेदसम्। अग्निन्धूतं वृणीमहे होतारं विश्ववेदसम्। अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम्। अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम्। अस्य यज्ञस्य सुक्रतुम्। अस्य यज्ञस्य सुक्रतुम्। अस्य यज्ञस्य सुक्रतुम्। येषामीशे पशुपतिः। येषामीशे पशुपतिः। येषामीशे पशुपतिः। पशूनां पशूनां चतुष्पदामुत च द्विपदाम्। चतुष्पदामुत च द्विपदाम्। चतुष्पदामुत च द्विपदाम्। येषामीशे पशुपतिः पशूनाम्। येषामीशे पशुपतिः पशूनाम्। येषामीशे पशुपतिः पशूनाम्। चतुष्पदामुत च द्विपदाम्। चतुष्पदामुत च द्विपदाम्। चतुष्पदामुत च द्विपदाम्। येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम्। येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम्। येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम्। निष्क्रीतोऽयम्। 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 यज्ञियं भागमेतो। यज्ञियं भागमेतो। यज्ञियं भागमेतो। निष्क्रीतोऽयं यज्ञियं भागमेतो। निष्क्रीतोऽयं यज्ञियं भागमेतो। निष्क्रीतोऽयं यज्ञियं भागमेतो। राजस्पोषा यजमानस्य सन्तो। राजस्पोषा यजमानस्य सन्तो। राजस्पोषा यजमानस्य सन्तो। निष्क्रीतोऽयं यज्ञियं भागमेतु राजस्पोषा यजमानस्य सन्तो। निष्क्रीतोऽयं यज्ञियं भागमेतु राजस्पोषा यजमानस्य सन्तो। निष्क्रीतोऽयं यज्ञियं भागमेतु राजस्पोषा यजमानस्य सन्तो। कद्रुद्राय प्रचेतसे। कद्रुद्राय प्रचेतसे। कद्रुद्राय प्रचेतसे। मीढुष्टमायतव्यसे। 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 कद्रुद्राय प्रचेतसे मीढुष्टमायतव्यसे। कद्रुद्राय प्रचेतसे मीढुष्टमायतव्यसे। कद्रुद्राय प्रचेतसे मीढुष्टमायतव्यसे। वोचे मशन्तमगुं हृदे। वोचे मशन्तमगुं हृदे।
वोचेमशन्तमगुं हृदे ॐ आप्यायस्व समेतु ते आप्यायस्व समेतु ते आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् विश्वतः सोमवृष्णियम् विश्वतः सोमवृष्णियम् आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् आप्यायस्व समेतु ते विश्वतः सोमवृष्णियम् भवावाजस्य सङ्गथे भवावाजस्य सङ्गथे भवावाजस्य सङ्गथे अप्सु मे सोमो अब्रवीत् अप्सु मे सोमो अब्रवीत् अप्सु मे सोमो अब्रवीत् अन्तर्विश्वानि भेषजा अन्तर्विश्वानि भेषजा अन्तर्विश्वानि भेषजा अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवम् अग्निं च विश्वशम्भुवम् अग्निं च विश्वशम्भुवम् आपश्च विश्वभेषजीः आपश्च विश्वभेषजीः आपश्च विश्वभेषजीः अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमाय सलिलानि तक्षति गौरीमिमाय सलिलानि तक्षति गौरीमिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी एकपदी द्विपदी सा चतुष्पदी एकपदी द्विपदी सा चतुष्पदी गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी गौरीमिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी अष्टापदी नवपदी बभूवुषी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् सहस्राक्षरा परमे व्योमन् सहस्राक्षरा परमे व्योमन् अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमे व्योमन् अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमे व्योमन् अष्टापदी नवपदी बभूवुषि सहस्राक्षरा परमे व्योमन् ॐ अग्निर्मूर्धा दिवः ककुत् ॐ अग्निर्मूर्धा दिवः ककुत् ॐ अग्निर्मूर्धा दिवः ककुत् पतिः पृथिव्या अयम् पतिः पृथिव्या अयम् पतिः पृथिव्या अयम् अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अग्निर्मूर्धा दिवः ककुत्पतिः पृथिव्या अयम् अपागं रेतागं सिजिन्वति अपागं रेतागं सिजिन्वति अपागं रेतागं सिजिन्वति स्योना पृथिवी स्योना पृथिवी स्योना पृथिवी भवान् रक्षरा निवेशनी भवान् रक्षरा निवेशनी भवान् रक्षरा निवेशनी स्योना पृथिवी भवान् रक्षरा निवेशनी स्योना पृथिवी भवान् रक्षरा निवेशनी स्योना पृथिवी भवान् रक्षरा निवेशनी यच्छा नः शर्म सप्रथाः यच्छा नः शर्म सप्रथा आह यच्छा नः शर्म सप्रथा आह क्षेत्रस्य पतिना वयम् क्षेत्रस्य पतिना वयम् क्षेत्रस्य पतिना वयम् हितेनेव जयामसि हितेनेव जयामसि हितेनेव जयामसि क्षेत्रस्य पतिना वयगुं हितेनेव जयामसि
क्षेत्रस्य पतिना वयगुम्भितेनेव जयामसि क्षेत्रस्य पतिना वयगुम्भितेनेव जयामसि गामश्वं पोषयित्वा गामश्वं पोषयित्वा स नो मृडातीदृशे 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 ॐ उद्बुध्यस्वाग्ने ॐ उद्बुध्यस्वाग्ने प्रतिजागृह्येनम् प्रतिजागृह्येनम् इष्टापूर्ते सगुं सृजेथा मयञ्च उद्बुध्यस्वाग्ने प्रतिजागृह्येनम् इष्टापूर्ते सगुं सृजेथा मयञ्च उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुं सृजेथा मयञ्च उद्बुध्यस्वाग्ने प्रतिजागृह्येनमिष्टापूर्ते सगुं सृजेथा मयञ्च पुनः कृण्वग्गस्त्वा पितरं युवानम् अन्वातागुं सेत्त्वयि तन्तुमेतम् पुनः कृण्वग्गस्त्वा पितरं युवानमन्वातागुं सेत्त्वयि तन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्ण्यप्त्रे स्थः विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्ण्यप्त्रे स्थो विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा
विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्ण्यप्त्रे स्थम् विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्ण्यप्त्रे स्थ विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोष्ण्यप्त्रे स्थ विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा ॐ बृहस्पते अतियदर्यो अर्हात् ॐ बृहस्पते अतियदर्यो अर्हात् ॐ बृहस्पते अतियदर्यो अर्हात् द्युमद्विभाति क्रतुमज्जनेषु द्युमद्विभाति क्रतुमज्जनेषु द्युमद्विभाति क्रतुमज्जनेषु बृहस्पते अतियदर्यो अर्हात् द्युमद्विभाति क्रतुमज्जनेषु बृहस्पते अतियदर्यो अर्हात् द्युमद्विभाति क्रतुमज्जनेषु बृहस्पते अतियदर्यो अर्हात् द्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्छवसर्तप्रजाता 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 तदस्मासु द्रविणन्धेहि चित्रम् तदस्मासु द्रविणन्धेहि चित्रम् तदस्मासु द्रविणन्धेहि चित्रम् यद्दीदयच्छवसर्तप्रजाता तदस्मासु द्रविणन्धेहि चित्रम् यद्दीदयच्छवसर्तप्रजाता तदस्मासु द्रविणन्धेहि चित्रम् यद्दीदयच्छवसर्तप्रजाता तदस्मासु द्रविणन्धेहि चित्रम् इन्द्रमरुत्व इह पाहि इन्द्रमरुत्व इह पाहि इन्द्रमरुत्व इह पाहि सोमं यथाशार्याते सोमं यथाशार्याते सोमं यथाशार्याते अपि वस्सुतस्य अपि वस्सुतस्य अपि वस्सुतस्य इन्द्रमरुत्व इह पाहि सोमं यथाशार्याते अपि वस्सुतस्य इन्द्रमरुत्व इह पाहि सोमं यथाशार्याते अपि वस्सुतस्य इन्द्रमरुत्व इह पाहि सोमं यथाशार्याते अपि वस्सुतस्य तव प्रणीति तव शूरशर्मन् तव प्रणीते तव शूरशर्मन् तव प्रणीते तव शूरशर्मन् आविवासन्ति कवयस्सु यज्ञाः आविवासन्ति कवयस्सु यज्ञाः आविवासन्ति कवयस्सु यज्ञाः तव प्रणीति तव शूरशर्मन्नाविवासन्ति कवयस्सु यज्ञाः तव प्रणीते तव शूरशर्मन्नाविवासन्ति कवयस्सु यज्ञाः तव प्रणीते तव शूरशर्मन्नाविवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्तात् ब्रह्मजज्ञानं प्रथमं पुरस्तात् ब्रह्मजज्ञानं प्रथमं पुरस्तात् विसीमतः सुरुचो वेन आवह विसीमतः सुरुचो वेन आवह विसीमतः सुरुचो वेन आवह ब्रह्मजज्ञानं प्रथमं पुरस्ताद् विसीमतः सुरुचो वेन आवह ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्धिया उपमा अस्य स बुद्धिया उपमा अस्य स बुद्धिया उपमा अस्य विष्ठा सतश्च योनिम् विष्ठाः सतश्च योनिम् विष्ठाः सतश्च योनिम् असतश्च विवह असतश्च विवह असतश्च विवह स बुद्धिया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवह स बुद्धिया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवह स बुद्धिया उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवह ॐ प्रवः शुक्राय भानवे भरध्वम्
ॐ प्रवः शुक्राय भानवे भरद्वम् ॐ प्रवः शुक्राय भानवे भरद्वम् हव्यं मतिं हव्यं मतिं चाग्नये सुपूतं चाग्नये सुपूतं हव्यं मतिं चाग्नये सुपूतं हव्यं मतिं चाग्नये सुपूतं यो दैव्यानि यो दैव्यानि मानुषा जनोगुंषे मानुषा जनोगुंषि यो दैव्यानि मानुषा जनोगुंषे यो दैव्यानि मानुषा जनोगुंषि अन्तर्विश्वानि अन्तर्विश्वानि विद्मना जिगाति अन्तर्विश्वानि विद्मना जिगाति शुक्रन्ते अन्यत् यजतन्ते अन्यत् शुक्रन्ते अन्यद्यजतन्ते अन्यत् विषुरूपे अहनीद्यौरिवासी शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषुरूपे अहनीद्यौरिवासी शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषुरूपे अहनीद्यौरिवासी शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषुरूपे अहनीद्यौरिवासी विश्वाहि माया अवसिस्वधावो भद्राते पूषन्निहरातिरस्तु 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 इन्द्राणि मासुनारिषो सुपत्नी महमश्रवम् इन्द्राणि मासुनारिषु सुपत्नी महमश्रवम् नह्यस्या अपरम् चनजरसा मरते पतिः नह्यस्या अपरं चनजरसा मरते पतिः इन्द्रं वो विश्वतस्परे हवामहे जनेभ्यः इन्द्रं वो विश्वतस्परि हवामहे जनेभ्यः अस्माकमस्तु केवलः ॐ शन्नो देवीरभिष्टये आपो भवन्तु पीतये ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये
ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शय्यारभिस्रवन्तु नः शय्यारभिस्रवन्तु नः शय्यारभिस्रवन्तु नः प्रजापतेन त्वदेतानि प्रजापतेन त्वदेतानि प्रजापतेन त्वदेतानि अन्यो विश्वा जातानि अन्यो विश्वा जातानि अन्यो विश्वा जातानि परिता बभूव परिता बभूव परिता बभूव प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु यत्कामास्ते जुहुमस्तन्नो अस्तु यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गस्यामपतयोरयीणाम् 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 यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गस्यामपतयोरयीणाम् यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गस्यामपतयोरयीणाम् यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गस्यामपतयोरयीणाम् इमय्यमप्रस्तरम् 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 आहिसीदाङ्गिरोभिः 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 पितृभिः संविधानः पितृभिः संविधानः पितृभिः संविधानः इमय्यमप्रस्तरमाहिसीदाङ्गिरोभिः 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 पितृभिः संविधानः पितृभिः संविधानः पितृभिः संविधानः इमय्यमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः इमय्यमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः इमय्यमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्राः आत्वा मन्त्राः आत्वा मन्त्राः कविशस्तावहन्तो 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 आत्वा मन्त्राः कविशस्तावहन्तो आत्वा मन्त्राः कविशस्तावहन्तो आत्वा मन्त्राः कविशस्तावहन्तो येन राजन् येन राजन् येन राजन् हविषामादयस्व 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 येन राजन् हविषामादयस्व येन राजन् हविषामादयस्व येन राजन् हविषामादयस्व आत्वा मन्त्राः कविशस्तावहन्त्वेन राजन् हविषामादयस्व आत्वा मन्त्राः कविशस्तावहन्त्वेन राजन् हविषामादयस्व आत्वा मन्त्राः कविशस्तावहन्त्वेन राजन् हविषामादयस्व ॐ कयानश्चित्रा भुवदूती ॐ कयानश्चित्र आभुवदूति ॐ कयानश्चित्र आभुवदूति सदा वृधः सखा सदा वृधः सखा सदा वृधः सखा ॐ कयानश्चित्रा भुवदूती सदा वृधः सखा ॐ कयानश्चित्र आभुवदूति सदा वृधः सखा ॐ कयानश्चित्र आभुवदूति सदा वृधः सखा कयाशचिष्ठया वृता कयाशजिष्ठया वृता कयाशजिष्ठया वृता आयङ्गौः पृष्णिरक्रमीत् आयङ्गौ पृष्णिरक्रमीत् आयङ्गौ पृष्णिरक्रमीत् असनन्मातरं पुनः असनन्मातरं पुनः असनन्मातरं पुनः आयङ्गौः पृष्णिरक्रमीत् असनन्मातरं पुनः आयङ्गौ पृष्णिरक्रमीत् असनन्मातरं पुनः
आयङ्गौः प्रश्निरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्सुवः पितरं च प्रयन्सुवः पितरं च प्रयन्सुवः यत्ते देवी निरृतिः यत्ते देवी निररतिः यत्ते देवी निररतिः आबबन्धदामग्रीवा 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 स्वविचर्त्यं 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 यत्ते देवी निरृतिराबबन्धदामग्रीवा स्वविचर्त्यं यत्ते देवी निरृतिराबबन्धदामग्रीवा स्वविचर्त्यं यत्ते देवी निरृतिराबबन्धदामग्रीवा स्वविचर्त्यम् इदन्ते तद्विश्याम्यायुषः इदन्ते तद्विश्याम्यायुषः इदन्ते तद्विश्याम्यायुषः न मध्या तथा जीवः न मध्या तथा जीवः न मध्या तथा जीवः इदन्ते तद्विश्याम्यायुषो न मध्या तथा जीवः इदन्ते तद्विश्याम्यायुषो न मध्या तथा जीवः इदन्ते तद्विश्याम्यायुषो न मध्या तथा जीवः पितुमध्ये प्रमुक्तः पितुमध्ये प्रमुक्तः पितुमध्ये प्रमुक्तः इदन्ते तद्विश्याम्यायुषो न मध्या तथा जीव पितुमध्ये प्रमुक्तः इदन्ते तद्विश्याम्यायुषो न मध्या तथा जीवः पितुमध्ये प्रमुक्तः इदन्ते तद्विश्याम्यायुषो न मध्या तथा जीवः पितुमध्ये प्रमुक्तः केतुं कृण्वन्न केतवे केतुं कृण्वन्न केतवे केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे पेशो मर्या अपेशसे पेशो मर्या अपेशसे ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे ॐ केतुं कृण्वन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः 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 ब्रह्मादेवानां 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 पदवीः कवीनां पदवीः कवीनां पदवीः कवीनां ऋषिर्विप्राणां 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 महिषो मृगाणां महिषो मृगाणां महिषो मृगाणां ब्रह्मादेवानां पदवीः कवीनां ब्रह्मादेवानां पदवीः कवीनां ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां ऋषिर्विप्राणां महिषो मृगाणां ऋषिर्विप्राणां महिषो मृगाणां ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां ब्रह्मादेवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां शेनो गृध्राणां शेनो गृध्राणां शेनो गृध्राणां स्वधितिर्वनानां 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 सोमः पवित्रम् सोमः पवित्रम् सोमः पवित्रम् अत्येतिरेभन् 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 शेनो गृध्राणागस्वदितिर्वनानां शेनो गृध्राणागस्वदितिर्वनानां शेनो गृध्राणागस्वदितिर्वनानां सोमः पवित्रमत्येतिरेभन् सोमः पवित्रमत्येतिरेभन् सोमः पवित्रमत्येतिरेभन् शेनो गृध्राणागस्वदितिर्वनानागुं सोमः पवित्रमत्येतिरेभन्
श्येनो गृध्राणागस्वधितिर्वनानागुं सोमः पवित्रमत्येतिरेभन् श्येनो गृध्राणागस्वधितिर्वनानागुं सोमः पवित्रमत्येतिरेभन् सचित्रचित्रम् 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 चितयन्तमस्मे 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 सचित्रचित्रम् चितयन्तमस्मे सचित्रचित्रम् चितयन्तमस्मे सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्र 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 चित्रतमं वयोधाम् चित्रतमम् वयोधाम् चित्रतमम् वयोधाम् सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमं वयोधाम् चन्द्रं रयिम् चन्द्रम् रयिम् चन्द्रम् रयिम् पुरुवीरं बृहन्तम् पुरुवीरम् बृहन्तम् पुरुवीरम् बृहन्तम् चन्द्रचन्द्राभिः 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 गृणते युवस्व गृणते युवस्व गृणते युवस्व चन्द्रं रयिं पुरुवीरं बृहन्तम् चन्द्रम् रयिम् पुरुवीरम् बृहन्तम् चन्द्रम् रयिम् पुरुवीरम् बृहन्तम् चन्द्रचन्द्राभिगृणते युवस्व चन्द्रचन्द्राभिगृणते युवस्व चन्द्रचन्द्राभिगृणते युवस्व चन्द्रं रयिं पुरुवीरं बृहन्तं चन्द्रचन्द्राभिगृणते युवस्व चन्द्रम् रयिम् पुरुवीरम् बृहन्तम् चन्द्रचन्द्राभिगृणते युवस्व चन्द्रम् रयिम् पुरुवीरम् बृहन्तम् चन्द्रचन्द्राभिगृणते युवस्व ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः हरिः ॐ हरिः ॐ